अस्तिवाचनाम हरि ओम ओम आनो भद्राः कृतवो जन्तु विश्वतो दब्दाशो अपरिताशो उद्भिदाः देवानो जथा शतमिद्रदे अशन्न प्राजुवो रक्षितारो दिवे दिवे देवानां भद्रासु मतिर्यजु यथान् देवानां गुङ्गातिरभिनो निवर्ततां मा देवानागुं सख्यमुपसेधिमा भयन् देवानयायुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदा उमहे वयं भगं वित्रमादितिं दक्षमश्रीधाम अर्जमणं वरुणगुं सोममस्विना सरस्वतीना सुभगमयस्करत तन्नो भातो भयो बुबातु वेखजन् तन्माता पृथ्वी तत्पिताद्यो तद्ग्रावाणा सोमसुतो मयो भुवस्तदस्विना शृणुतं दिष्णाजुवाम तमीशानं जगतस्तस्तु गजवातिन् दियञ्जिन्मवमशे उमये वयम् ओखानो जथा वेदशामशतब्रधे रक्षिता पाजुरदब्धा स्वस्ताय स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहद्पतिर्दधातु पृषदश्वा मारुताः प्रश्नेमातरः शुभं जावानो विदधे कुजग्मयः अग्निजुवां मानवाः सूरजक्षसो विश्वेनो देवाय वशागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः तुष्टो भागुंसस्तानो विर्व्यसे वाहिते वाहिताञ्जदायो शतभिन्नो शरदो अन्ति देवा जत्रा नश्चक्राजरशन्तनो नाम पुत्राशो जत्रा पितरो भवन्ति मानो पदयारीरिखतायुर्गन्धो अदितिर्द्योरदितिरन्तरिक्षमादितिर्माता स पिता स पुत्रा विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्ज्वानित्वाम् द्यो शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो जताः समीयसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु ओम श्रीमन्महागणाधिपतये नमः ओम लक्ष्मीनारायणाभ्यां नमः ओम उमामहेश्वराभ्यां नमः ओम वाणी हिरण्यगर्भाभ्यां नमः ओम सचे पुरन्दराभ्यां नमः ओम मातृपितृचरणकमलेभ्यो नमः ओम इष्टदेवताभ्यो नमः ओम कुलदेवताभ्यो नमः ओम ग्रामदेवताभ्यो नमः ओम स्थानदेवताभ्यो नमः ओम वास्तुदेवताभ्यो नमः ओम सर्वेभ्यो देवेभ्यो नमः ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः ओम सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः ओम विश्वेशं माधवं ढुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गंगां भवानीं मणिकर्णिकां वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सुमुखश्चैकदन्तः
गजमुखश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि पठे चुणयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते सर्वदा सर्वकार्येषु नाशिते श्याममङ्गलम् येषां हृदयस्थितो भगवान् मङ्गला यतनो हरिः तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते घ्रियुगं स्मरामि लाभस्तेषां जयस्तेषां पराजया येषामिन्दीवरश्यामो हृदयस्थितो जनार्दनः यत्र योगेश्वरा कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुखं दमजं नित्यं व्रजामि शरणं हरिं सर्वेष्वारम्भकार्येषु त्र्यस्त्रिभुवनेश्वराः देवादिशन्तु न सिद्धिं ब्रह्मेशान् जनार्दनाः विनायकं गुरुं भानुं ब्रह्मा विष्णु महेश्वरान् सरस्वती प्रणम्यादो सर्वकामार्थ सिद्धये ओं श्रीमन्महा गणाधिपतये नमः संकल्पाचले संकल्प